गत कक्षायाम् इकारान्त शब्दान् वयं दृष्टवन्तः। तत्र हरिशब्दं, मतिशब्दं, दधिशब्दं च वयम् अवलोकितवन्तः। तत्र ईकारान्त स्त्रीलिङ्गशब्दः अपि वर्तते। नदी, नद्यौ, नद्यः, नदीं, नद्यौ, नदीः इति भवेत्, नद्यः इति जातं, नदीः, नद्या, नदीभ्यां, नदीभ्यां, नदीभिः, नद्यै, नदीभ्यां, नदीभ्यः, नद्याः, नदीभ्यां, नदीभ्यः, नद्याः, नद्योः, नदीनां, नद्याः, नद्यां, नद्योः, नदीषु, हे नदी, हे नद्यौ, हे नद्यः इति। अत्र नदी, नद्यौ, नद्यः प्रथमा विभक्तौ एकवचने विसर्गः नास्ति। बहुषु शब्देषु विसर्गः नास्ति। कुत्र इति चेत् यत्र स्त्री प्रत्ययः भवति, नीप्, ङीष्, ङीन् इति ईकार प्रत्ययाः सन्ति, स्त्री प्रत्ययाः, ते भवन्ति चेत् विसर्गः नास्ति। यदि ङीप्, ङीष्, ङीन् इति स्त्री प्रत्ययाः न भवन्ति, परन्तु केचन शब्दाः ईकारान्ताः स्त्रीलिङ्गे सन्ति, तर्हि तत्र विसर्गः भवति। यथा लक्ष्मीः, श्रीः, तत्र विसर्गः वर्तते, ईकारान्त स्त्रीलिङ्गशब्दः एव। लक्ष्मीः, लक्ष्म्यौ, लक्ष्म्यः, अन्यत् सर्वं समानं, परन्तु प्रथमा विभक्तौ एकवचने लक्ष्मीः इति विसर्गो भवति, श्रीः इति विसर्गो भवति। यत्र स्त्री प्रत्ययाः भवन्ति तत्र प्रथमा विभक्तौ एकवचने विसर्गः न भवति। अतः नदी, नद्यौ, नद्यः, गौरी, गौर्यौ, गौर्यः, लेखनी, लेखन्यौ, लेखन्यः, नर्तकी, नर्तक्यौ, नर्तक्यः, एवं बहवः शब्दाः भवन्ति। तत्र कुतः विसर्गः भवति न भवति इति ज्ञातुं स्त्रीप्रत्ययप्रकरणम् आवश्यकं भवति। व्यवहारेण सामान्यतः वयं ज्ञातुं शक्नुमः कुत्र ईकारान्त शब्देषु विसर्गः न भवति अथवा भवति इति। अन्यत्र विशेषः नास्ति। अत्र तावत् एकमेव रूपं, मति शब्दे चतुर्थी विभक्तिम् आरभ्य रूपद्वयम् उक्तमासीत् एकवचने, अत्र तु एकमेव रूपं, परन्तु संबोधने हे नदी इति भवति, हे नदी इति न भवति, हे नदी। तत्र अम्बार्थनद्योर्ह्रस्वः इति ह्रस्वो भवति, अतः हे नदी, हे गौरी, हे लेखनी, हे नर्तकी एवं रूपेण संबोधने सर्वत्र ह्रस्वो भवति। पुनश्च द्वितीया विभक्तौ बहुवचने नदीः इति, कदाचित् भ्रमवशात् नदीन् इति केचन वदेयुः, परन्तु नदीः इति द्वितीया बहुवचने विसर्गः एव भवति, न तु नकारः। नकारः केवलं पुल्लिङ्गे एव, रामान्, कृष्णान्, मुकुन्दान्, गोविन्दान् एवं रूपेण पुल्लिङ्गशब्दे एव हरीन्, गुरून्, भानून्, इकारान्तो वा भवतु उकारान्तो वा भवतु, पुल्लिङ्गशब्दविषये एव नकारो भवति। स्त्रीलिङ्गे नपुंसके नकारः नास्ति द्वितीया बहुवचने। अन्यत्र विशेषः नास्ति। एवमेव गौरी, गौर्यौ, गौर्यः, गौरीं, गौर्यौ, गौरीः, एवमेव नर्तकी इत्यादयः शब्दाः चालनीयाः ईकारान्त स्त्रीलिङ्गविषये। पुनः
उकारांत पुल्लिंगः भानुः भानू भानवः भानुं भानू भानून् भानुना भानुभ्यां भानुभिः भानवे भानुभ्यां भानुभ्यः भानोः भानुभ्यां भानुभ्यः भानोः भान्वोः भानूनां भानौ भान्वोः भानुषु हे भानो हे भानु हे भानवः। एवमेव विष्णु शब्दः गुरु शब्दः उकारान्ताः ये पुल्लिंग शब्दाः सन्ति ते एवमेव चलन्ति। अत्र चतुर्थ्यैकवचने भानवे गुरवे विष्णवे इति भवति। भानवे नमः गुरवे नमः विष्णवे नमः। केचन भ्रमवशात् गुरुवे नमः इति वदन्ति भानुवे नमः इति वदन्ति यतोहि भानुशब्दः अस्ति उकारान्तः अतः चतुर्थेकवचनेपि भानुवे नमः इति भवति अथवा गुरुवे नमः इति भवति इति केचन व्यवहारे वदन्ति परन्तु दोषः। गुरवे नमः विष्णवे नमः भानवे नमः इत्येव रूपम्। अतः भानुवे विष्णुवे गुरुवे इति न भवति। गुरवे नमः भानवे नमः इति चतुर्थेकवचने उकारान्त पुल्लिंग शब्द विषये एवमेव निर्णयः। अत्र कस्यापि सन्देहः मास्तु। एवं संबोधनैकवचने भानो हे भानो इति भवति। हे विष्णु हे गुरो यथा हे हरे हे कवे हे कपे एवं रूपेण इकारान्त शब्द विषये एकारो भवति तथा उकारान्त शब्द विषये ओकारो भवति। अतः इकारान्त ओकारान्त शब्द विषये समानता वर्तते। तत्र यकारो भवति अत्र वकारो भवति। हरिः हरि हरयः हरि इकारः अस्ति अतः हरि हरयः यकारः। अत्र उकारः अस्ति अतः भानवः। अग्रेपि भानवे हरये अतः इकारान्तस्य उकारान्तस्य शब्दस्य विषये समानता अस्ति। केवलं यकार वकारयोः भेदः तावदेव। यकारस्य स्थाने वकारः इति भावयन्तु तावदेव। अतः अन्यत् सर्वं नाम हरिशब्दवदेव सर्वमपि हरिशब्दवदेव। अतः अत्र व्यत्यासः नास्ति केवलम् उकारः वकारः तावदेव। यतोहि उकारान्त शब्दः अस्ति अतः उकारस्य गुणः इति चेत् वकारो भवति। अतः वकारः भानवः एवं भानवे। अन्यत्र समानता अस्ति। एवं भान्वोः हर्योः यत्र यकारः तत्र अत्र वकारः तावदेव। इकारान्त उकारान्त शब्द विषये अयमेव लघु भेदः। अनन्तरम् उकारान्त नपुंसकलिंग शब्दः मधु शब्दः वर्तते। मधु मधुनी मधूनि मधु मधुनी मधूनि मधुना मधुभ्यां मधुभिः मधुने मधुभ्यां मधुभ्यः मधुनः मधुभ्यां मधुभ्यः मधुनः मधुनोः मधूनां मधुनि मधुनोः मधुषु हे मधो हे मधु हे मधुनी हे मधूनि। संबोधनैकवचने अत्र रूपद्वयं भवति। हे मधो हे मधु इति। मधु इति हनी शहद इत्यर्थः। मधुः इति उकारान्त पुल्लिंगः अपि अस्ति। तत्र मधुः इति राक्षसः यथा मधुसूदनः इति शब्दः वर्तते। मधुं सूदयति इति मधुसूदनः। मधुः इति कश्चन राक्षसः तं नाशयति मारयति हिंसयति इति मधुसूदनः विष्णुः इति मधुशब्दस्य तत्र राक्षसः इत्यर्थः। अतः पुल्लिङ्गे वर्तते भानुशब्दवत् चलति मधुः मधु मधवः इति। अत्र तावत् मधुशब्दः शहद हनी इत्यर्थे वर्तते अतः नपुंसके मधु मधुनी मधूनि एवमेव चलति। अत्र प्रथमा द्वितीयायां
समानता अस्ति, यतोहि नपुंसके सर्वत्र प्रथमाविभक्तौ द्वितीयाविभक्तौ च समानता भवति। पुनश्च अन्यत् सर्वं हरि शब्दवत्, हरिणा, हरि रकारः अस्ति, हरिणा इति नकारः, अत्र रकारः नास्ति, अतः मधुना इत्येव भवति, न तु मधुना। एवमेव मधुने ए हरये ए अस्ति, मधुनः हरेः विसर्गः, तत्र नकारः नुमागमः अस्ति इति कृत्वा नकारः अस्ति, इकोचि विभक्तौ इति नुमागमो वर्तते, तेन कारणेन मधुने, मधुनः, मधुनः एवं रूपेण नकारः दृश्यते। संबोधनैकवचने उक्तमेव रूपद्वयं गुणः भवति न भवति इति, ततः मधो मधु, हे मधो इत्यपि वक्तुं शक्यते, हे मधु इत्यपि वक्तुं शक्यते। केवलं प्रथमा द्वितीया द्विवचने बहुवचने एव अवधानं दातव्यम् उच्चारणसन्दर्भे, यतोहि मधुनी इति धू इति ह्रस्वः, नी इति दीर्घः द्विवचने, बहुवचने विपरीतं, धू इति दीर्घः, नी इति ह्रस्वः, मधुनी मधूनि इति स्पष्टतया उच्चारणं तत्र कर्तव्यमिति सर्वैः अवधानं दातव्यं तावदेव। एवं रूपेण उकारान्तशब्दाः सामान्यतया समाप्ताः। इदानीं ऋकारान्तशब्दः वर्तते पितृशब्दः, अत्र मुख्यशब्दाः एव स्वीकृताः, इतोपि शब्दाः बहवः सन्ति, परन्तु तत्सर्वं अस्मिन् पाठ्यक्रमे नापेक्षितं, परन्तु व्यवहारसन्दर्भे सर्वेपि शब्दाः आवश्यकाः। क्रमेण रूपचन्द्रिकादिदर्शनेन भवन्तः अन्यानपि शब्दान् पठितुं शक्नुवन्ति। अतः अत्र उदाहरणमात्रमेव केवलं केचन एव शब्दाः स्वीकृताः। पितृशब्दः ऋकारान्तः पुल्लिङ्गः, पिता पितरौ पितरः, पितरं पितरौ पितॄन्, पित्रा पितृभ्यां पितृभिः, पित्रे पितृभ्यां पितृभ्यः, पितुः पितृभ्यां पितृभ्यः, पितुः पित्रोः पितॄणां, पितरि पित्रोः पितृषु, हे पितः हे पितरौ हे पितरः, पिता पितरौ पितरः, ऋकारान्त पुल्लिङ्गः पितृशब्दः। एवमेव कर्तृशब्दः अस्ति, धातृशब्दः अस्ति, हर्तृशब्दः अस्ति, भर्तृशब्दः अस्ति, तत्र सर्वत्रापि भर्ता भर्तारौ भर्तारः एवं भवति। अत्र पितरौ पितरः, तत्र भर्तारौ भर्तारः आकारो भवति, अत्र आकारः नास्ति, अयमेव भेदः, अन्यत् सर्वं समानम्। एवमेव भर्तारं भर्तारौ भर्तॄन्, भर्त्रा भर्तृभ्याम् अन्यत् सर्वं समानं, केवलं प्रथमा एवं प्रथमाविभक्तौ द्वितीयाविभक्तौ च कश्चन भेदः अस्ति अन्येषां ऋकारान्त पुल्लिङ्गशब्दानां विषये। एवमेव कर्ता कर्तारौ कर्तारः, कर्तारं कर्तारौ कर्तॄन्, कर्त्रा कर्तृभ्यां कर्तृभिः, अन्यत् सर्वं समानं, केवलं प्रथमाविभक्तौ द्वितीयाविभक्तौ च व्यत्यासः अस्ति। अत्र ह्रस्वः, अन्यत्र सर्वत्र दीर्घः, अतः अन्यत्र सर्वत्र नाम कर्तृ हर्तृ भर्तृ इत्यादि त्रिजन्तशब्देषु दीर्घो भवति इति तात्पर्यम्। धर्ता धर्तारौ धर्तारः, धर्तारं धर्तारौ धर्तॄन्, एवं रूपेण बहवः शब्दाः पठिता पठितारौ पठितारः, पठितारं पठितारौ पठितॄन्, एवं कोटिशः शब्दाः भवन्ति ऋकारान्ताः। अत्र पितृशब्दः स्वीकृतः, केवलं प्रथमायां द्वितीयायां च एव अन्येषां पितृशब्दस्य च भेदः, अन्यत् सर्वं अन्यासु विभक्तिषु सर्वेषां शब्दानां समानता अस्ति इत्यर्थः। एवमेव स्त्रीलिङ्गशब्दः मातृ इति, अत्रापि ह्रस्व एव, माता मातरौ मातरः, मातरं मातरौ मातॄः, तत्र पितॄन् यत् पुल्लिङ्गे नकारः भवति इति उक्तं पूर्वम्, अत्र स्त्रीलिङ्गे अस्ति, अतः मातॄन् इति नकारो न भवति, मातृः इति विसर्गः एव, द्वितीया बहुवचने विसर्गः एव भवति, अन्यत् सर्वं समानं, पित्रा पितृभ्याम् इतिवत् मात्रा मातृभ्यां मातृभिः, मात्रे मातृभ्यां मातृभ्यः, मातुः मातृभ्यां मातृभ्यः, मातुः मात्रोः मातॄणां, मातरि मात्रोः मातृषु, हे मातः हे मातरौ हे मातरः इति तृतीयातः आरभ्य पितृशब्दवदेव, केवलं
अत्र द्वितीया विभक्तौ बहुवचने एव व्यत्यासः अस्ति। मातृः तत्र पितॄन्, अन्यत् सर्वं समानम्। परन्तु कर्तृ हर्तृ भर्तृ इत्यादयः ये शब्दाः सन्ति तेषां स्त्रीलिङ्गे कथम् इति चेत् कर्त्री हर्त्री भर्त्री धर्त्री एवं रूपेण नदी शब्दवत् भवन्ति। यतोहि रन्नेभ्यो ङीप् इति स्त्री प्रत्ययः भवति, तेन कारणेन कर्त्री हर्त्री भर्त्री इति नदी शब्दवत् चलति, गौरी शब्दवत् चलति। अतः कर्त्री कर्त्र्यौ कर्त्र्यः, कर्त्रीं कर्त्र्यौ कर्त्रीः एवं रूपेण नदी शब्दवत् चलति। अत्र मातृशब्दः एव विशिष्टः, एवं श्वश्रुशब्दः ननान्द्रशब्दः इति केचन शब्दाः सन्ति स्त्रीलिङ्गे मातृशब्दवत् चलन्ति। अन्ये सर्वेपि स्त्रीलिङ्गे ऋकारान्तशब्दाः ईकारान्तशब्दवत् नाम नदी शब्दवत् चलन्ति इति आशयः। अतः हर्त्री भर्त्री कर्त्री इति दीर्घ ईकारान्त स्त्रीलिङ्गशब्दाः भवन्ति। अन्यत्र अत्र कोऽपि विशेषः नास्ति, केवलं द्वितीया बहुवचने एव तदुक्तम्। अतः मातृः वदामि, मातृशक्तिः, मातृः मातरः, गावो मे मातरः सन्तु पितरः सन्तु गोवृषः इति एवं श्लोकाः सन्ति। तादृश सन्दर्भे मातरौ मातरः पितरौ पितरः इति द्विवचने बहुवचने प्रयोगाः भवन्ति। पालकः पिता भवति, पोषकः पिता भवति, तदा पालक पितरौ इति प्रयोगः। पितरः एवमेव मातरौ, जन्मदात्री माता वर्तते, पोषयित्री माता वर्तते, तदा मातरौ मातरः एवं रूपेण द्विवचने बहुवचनेपि एतेषां शब्दानां प्रयोगो भवति तादृशसन्दर्भे। अन्यथा मम माता मम पिता इति एकवचनमेव युक्तम्। इदानीं ऋकारान्त नपुंसकलिङ्गशब्दः कर्तृशब्दः, कर्तृकर्तॄणि कर्तॄणि कर्तृकर्तॄणि कर्तॄणि। तृतीयातः रूपद्वयं भवति एकवचने, कर्त्रा कर्तृणा, कर्तृभ्यां कर्तृभिः, कर्त्रे कर्तृणे कर्तृभ्यां कर्तृभ्यः, कर्तुः कर्तृणः कर्तृभ्यां कर्तृभ्यः, कर्तुः कर्तृणः कर्त्रोः कर्तॄणां, कर्तरि कर्तृणः कर्तरि कर्तॄणि इति भवेत्, तत्र दोषः अस्ति। कर्त्रोः कर्तृषु, हे कर्तृ हे कर्तॄणि हे कर्तॄणि। तत्र तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य इति एकः नियमः अस्ति। अतः पुल्लिङ्गवदपि भवति नपुंसकवत्, नाम नपुंसके एव परन्तु पुल्लिङ्गवत् एकं नपुंसकवत्, यथा मधुने मधुना मधुने मधुनः मधुनः इतिवत् एकं रूपं भवति। एवञ्च तृतीयातः सप्तमीपर्यन्तम् एकवचने रूपद्वयं नपुंसके ऋकारान्तशब्दविषये, अन्यत्र नास्ति। एवं रूपेण मुख्यतया स्वरान्तशब्दाः समाप्ताः। तत्र मध्ये सर्वनामशब्दः अपि उक्तः, क्वचित् किं शब्दः यद् शब्दः तद् शब्दः अपि मध्ये उक्तः। अतः ये प्राधान्येन व्यवहारे सन्ति ते शब्दाः आदौ स्वीकृताः। इदानीं हलन्तशब्दः अस्ति, व्यञ्जनान्तशब्दः अस्ति, नकारान्तपुल्लिङ्गशब्दः राजन् इति। राजा राजानौ राजानः, राजानं राज्ञौ राज्ञः, राज्ञा राजभ्यां राजभिः, राज्ञे राजभ्यां राजभ्यः, राज्ञः राजभ्यां राजभ्यः, राज्ञः राज्ञोः राज्ञां राज्ञि राजनि, राज्ञोः राजसु। हे राजन् हे राजानौ हे राजानः, अत्रापि दोषः आगतः। हे राजानः इति भवति। एवमेव आत्मन् शब्दः अपि चलति। आत्मा आत्मानौ आत्मानः, आत्मानम् आत्मानौ आत्मनः, तत्र आत्मनः इति राज्ञः इति वत् न भवति, आत्मनः इति रूपं भवति।
सप्तम्याम् एकवचनेपि विशेषः अस्ति। रूपद्वयम् राज्ञि राजनि विभाषानिश्योः इति अस्ति। अतः विकल्पेन राज्ञि राजनि राजनि भक्तिः अथवा राज्ञि भक्तिः इति उभयथापि प्रयोगः शक्यते। राजा आत्मा आत्मन् शब्दविषये अकारस्य लोपो नास्ति। राजन् इति शब्दविषये राज्ञः राजानं राजानौ इति अत्र दोषः अस्ति। राजा राजानौ राजानः राजानं राजानौ राज्ञः। राज्ञा राजभ्यां राजभिः राज्ञे राजभ्यां राजभ्यः राज्ञः राजभ्यां राजभ्यः राज्ञः राज्ञोः राज्ञां राज्ञि राजनि राज्ञोः राजसु हे राजन् इति तत्र नकारः। हे राजन् इत्येव नकारस्य लोपो नास्ति। अनन्तरं हलन्त शब्देषु एकः स्त्रीलिङ्गशब्दः स्वीकृतः। बहवः सन्ति। उदाहरणार्थम् एकः शब्दः स्वीकृतः। सरित् सरितौ सरितः सरितं सरितौ सरितः सरिता सरिद्भ्यां सरिद्भिः सरिते सरिद्भ्यां सरिद्भ्यः सरितः सरिद्भ्यां सरिद्भ्यः सरितः सरितोः सरितां सरिति सरितोः सरित्सु हे सरित् हे सरितौ हे सरितः। एतेषाम् अथवा एतादृशानां शब्दानां चालने क्लेशेव नास्ति। यतोहि सुलभतया ज्ञातुं शक्यन्ते एतादृशशब्दाः। तकारान्तस्त्रीलिङ्गः अस्ति तर्हि सरित् सरितौ सरितः एवं रूपेण सुलभतया एतादृशशब्दाः चालयितुं शक्यन्ते। सरित् इति नदी इत्यर्थः। सरित् शब्दस्य नदी। महोदय सरिता अपि आकारान्त नदीवत् समानार्थी एव अस्ति खलु? सरिता इति सरिता सरिता आकारान्त शब्दो वा? आकारान्त आम् नदी अर्थे उपयुज्यते वा? हिन्द्यां तु अस्ति। नास्ति। संस्कृते सरित् इति तकारान्त एव। तद् भाषा प्रभावः। सरित् इति तकारान्त एव वर्तते। कोशेऽपि नदी सरित् अस्तु सरिता इति तत् हिन्द्यां स्यात्। इदानीं तकारान्त नपुंसकः जगत् शब्दः। जगत् जगति जगन्ति जगत् जगति जगन्ति। अत्र बहुत्र व्यत्यासः अस्ति। क्वचित् पचन्ति पचन्ति दीव्यन्ति दीव्यन्ति एवं रूपेण द्विवचने बहुवचने च रूपाणि भवन्ति। क्वचित् नकारः नैव भवति यथा अत्र जगति जगन्ति। कदाचित् तुदत् तुदन्ति तुदति तुदन्ति एवं रूपद्वयमपि भवति। अतः केषुचित् शब्देषु विशेषो वर्तते। सामान्यतया एवं रूपेण शब्दाः चलन्ति। जगत् जगति जगन्ति जगत् जगति जगन्ति जगता जगद्भ्यां जगद्भिः जगते जगद्भ्यां जगद्भ्यः जगतः जगद्भ्यां जगद्भ्यः जगतः जगतोः जगतां जगति जगतोः जगत्सु हे जगत् हे जगति हे जगन्ति। जगत्यां जगत् इति जगति इति ईकारान्त स्त्रीलिङ्गः अपि अस्ति। जगत् जगति जगत्यौ जगत्यः इति नदी शब्दवत् जगत्यां जगत् इति कोशः। जगति प्रपञ्चः इत्यर्थे जगत् इति नपुंसके अपि अस्ति जगति इति स्त्रीलिङ्गे अपि अस्ति। ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति वेदान्तवाक्यम्। अत्र जगत् मिथ्या जगत् इति नपुंसके
स्वीकृतम्। एवं जगन्नाथः, जगतः नाथः, जगन्नाथः, तत्रापि जगत् इति वर्तते। क्वचित् जगती शब्दस्यापि प्रयोगः अस्ति स्त्रीलिङ्गे, अतः स्त्रीलिङ्गेपि चलति नपुंसकेपि चलति, परन्तु अत्र जगत् इति तकारान्तः, तत्र जगती इति ईकारान्तः। एवं जगदित्यर्थे पुल्लिङ्गेपि नपुंसक स्त्रीलिङ्गेपि नपुंसकेपि इति आशयः। इदानीं सर्वनाम शब्दः अस्ति अस्मत् शब्दः। अयं शब्दः त्रिषु लिङ्गेषु समानः। अस्य पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसके च भेदः नास्ति। अहं पुरुषः, अहं महिला, अहम् इति यदि नपुंसके उच्यते तदापि अहम् इत्येव भवति। अस्मदिति कुत्रापि स्पष्टतया न दृश्यते, क्वचित् अस्मान् इत्यादिषु एव किञ्चित् दृश्यते। संपूर्णतया अस्मत् शब्दस्य प्रयोगः व्यस्ते नास्ति। समासे अस्मत्पुत्रः इत्यादिषु अस्मदिति श्रूयते समस्तपदे, परन्तु व्यस्ते अस्मदिति संपूर्णतया कुत्रापि न श्रूयते। अस्मदिति शब्दस्य स्थाने भिन्न भिन्न आदेशाः उक्ताः सन्ति। त्वाहावेकवचने इत्यादिषु अहम् इति, युवावो द्विवचने इति युवाव इति, एवं रूपेण भिन्न भिन्न आदेशाः उक्ताः सन्ति। अतः अस्मत् शब्दस्य संपूर्णं परिवर्तनमेव वर्तते। अहम्, आवां, वयं, मां, मा, आवां नौ अस्मान् नः, मया आवाभ्याम् अस्माभिः, मह्यं मे आवाभ्यां नौ अस्मभ्यं नः, मत् आवाभ्याम् अस्मत्, मम मे आवयोः नौ अस्माकं नः, मयि आवयोः अस्मासु, हे अहं, हे आवां, हे वयम्। अत्र संबोधनस्य प्रयोगः विशिष्टसन्दर्भे भवति, यतोहि त्यदादीनां संबोधनं नास्ति इत्युत्सर्गः इति तस्मिन्नेव दिने उक्तं। त्यद्, तद्, यद्, एतद्, इदम्, अदस्, एक, द्वि, युष्मद्, अस्मद् एतेषां शब्दानां संबोधनं सामान्यतः नास्ति। विशिष्टसन्दर्भे स्वस्य कृते एव संबोधनं क्रियते, जागरणं क्रियते, तदा हे अहम् एवं रूपेण विशिष्टसन्दर्भे प्रयोगः शक्यते। सुतरां नास्ति इति नास्ति, परन्तु सामान्यव्यवहारे एतेषां शब्दानां त्यदादीनां संबोधनं नास्ति इति तात्पर्यम्। अत्र द्वितीयायां, चतुर्थ्यां, षष्ठ्यां च रूपद्वयमस्ति। मां, मा, एवं मह्यं, मे, मम, मे। रूपद्वयमस्ति। मां कथयतु, मा कथयतु इति उभयमपि समानं, परन्तु एकं ज्ञातव्यम्, एकः विषयः ज्ञातव्यः। द्वितीयं रूपं यद् वर्तते, मा, मे, मे एवं रूपेण वैकल्पिकं द्वितीयं रूपं यदस्ति तत् आरम्भे कर्तुं न शक्यते। इदानीं मम नाम शिवरामः इति अस्ति, तर्हि मे नाम शिवरामः इति वक्तुं न शक्यते। तत्र मम, यतोहि वाक्यस्य आरम्भः, आरम्भे वाक्यस्य आरम्भे द्वितीयस्य वैकल्पिकस्य रूपस्य प्रयोगः न शक्यते, यतोहि पदात् इति अधिकारो वर्तते। पदात् अनन्तरमेव, नाम एकं पदं पूर्वं भवेत्, अनन्तरमेव एतेषां वैकल्पिकानां प्रयोगो भवति इति नियमः। अतः भवान् मा कथयतु इति वक्तुं शक्यते, भवान् मां कथयतु इति तात्पर्यं। तत्र पुनः सन्देहो भवति, मा कथयतु इत्युक्ते न कथनीयम् इति वा अथवा मां कथनीयं वा इति विशिष्टव्यवहारः यदि कर्तव्यः, तस्मिन् सन्दर्भे अवश्यं प्रयोगः शक्यते। मां कथयतु इति सुलभतया वयं व्यवहारे वदामः, परन्तु भवान् मा कथयतु इत्यपि शुद्धमेव। तत्र मा कथयतु इत्यनेन अर्थद्वयं भासते, न कथनीयम् इति वा अथवा मां
प्रति कथनीयम् इति वा इति तत्र सन्देहो भवति। तथा विशिष्टसन्दर्भे शब्दवैचित्र्यसन्दर्भे अवश्यं प्रयोगः शक्यते, दोषो नास्ति। परन्तु मा नौ नः मे नौ नः मे नौ नः एवं द्वितीयं रूपं यदस्ति तस्य वाक्यस्य आरम्भे प्रयोगः न शक्यते इति विशिष्य अस्माभिः अवगन्तव्यम्। अतः मम नाम इत्येव वक्तव्यं, मे नाम इति न वक्तव्यम्। अत्र विद्यमानस्य मे नाम इति वक्तुं शक्यते, आरम्भे एव मे नाम इति वक्तुं न शक्यते, मम नाम इत्येव वक्तव्यम्। अतः मह्यं ददातु, भवान् मे ददातु इति वक्तुं शक्यते, केवलं मे ददातु इति वक्तुं न शक्यते। तात्पर्यम् एतावदेव। वाक्यस्य आरम्भे प्रथमवाक्यं वा भवतु, द्वितीयवाक्यं वा भवतु, कुत्रापि वा भवतु, वाक्यस्य आरम्भे द्वितीयस्य विकल्पस्य प्रयोगः न शक्यते इति तात्पर्यम्। एवमेव युष्मशब्दविषयेपि समानः नियमः। तत्रापि वैकल्पिकं रूपं वर्तते, तत्रापि एवमेव ज्ञातव्यं, वाक्यस्य आरम्भे न शक्यते। एकं पदं च तु किमपि एकं लघुपदं वा लघुशब्दो वा वर्तते चेदपि पर्याप्तम्। आरम्भपदं न स्यात् तावदेव। वाक्ये आरम्भः अनेन वैकल्पिकरूपेण न भवति इत्येव तात्पर्यम्। इदानीं दकारान्तः युष्मद् शब्दः, अयमपि त्रिषु लिङ्गेषु समानः। त्वं बालिका, त्वं बालकः, एवं रूपेण त्वं मित्रम् अथवा अन्यत् त्वं यानम् इति वा विशिष्टसन्दर्भे नपुंसकेऽपि शक्यते। अतः त्रिषु लिङ्गेषु एतान्येव रूपाणि भवन्ति। त्वं युवां यूयं, त्वां त्वा युवां वां युष्मान् वः, त्वया युवाभ्यां युष्माभिः, तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः, त्वत् युवाभ्यां युष्मत्, तव ते युवयोः वां युष्माकं वः, त्वयि युवयोः युष्मासु, हे त्वं हे युवां हे यूयम्। अत्रापि संबोधनस्य प्रयोगः विशिष्टसन्दर्भे एव भवति, सामान्यव्यवहारे न भवति। तत्रापि त्वा, भवान् मा कथयतु इतिवत् अहं त्वा कथयामि, अहं त्वां कथयामि इति शक्यते। त्वा कथयामि इति न शक्यते। तत्र आदौ किञ्चित् पदम् अवश्यं भवेत्। अतः वाक्यस्य आरम्भे वैकल्पिकस्य त्वा वां वः ते वां वः इत्यादीनां प्रयोगः नैव शक्यते। अतएव नमस्ते इति वदामः। नमस्ते यतोहि नमः इति आदौ वर्तते, अतः नमस्ते नमो वः एवं भवति। ते नमः इति न भवति, नमस्ते इत्येव। अतएव सर्वत्र नमस्ते नमस्ते इत्येव वर्तते। ते नमः पदच्छेदार्थं वक्तुं शक्नुमः, अन्वयार्थं वक्तुं शक्नुमः, परन्तु प्रयोगं कर्तुं न शक्नुमः वाक्ये। बोधार्थं अन्वयार्थं ते नमः एवं लेखितुं शक्नुमः तावदेव, परन्तु व्यवहारसन्दर्भे नमः ते इत्येव वक्तव्यं, नमस्ते इत्येव वक्तव्यं, ते नमः इति न वक्तव्यम्। एवं तुभ्यं नमः शक्यते, नमो वः इति शक्यते, युष्मभ्यं नमः इति शक्यते। अतः वैकल्पिकप्रयोगाणाम् आदौ प्रयोगो न भवति। अत्रापि अस्मत् शब्दवत् क्वचिदेव युष्म युष्म इति दृश्यते, कुत्रापि युष्मद् इति नास्ति। समासे भवितुमर्हति युष्मत् पुत्रः इत्यादिषु, व्यस्ते तावत् साक्षात् नास्ति। अतः एतत् शब्दद्वयं विशिष्य सर्वैः कण्ठस्थीकरणीयं, यतोहि अत्र कापि समानता केनापि नास्ति, केनापि रूपेण समानता नास्ति, केनापि शब्देन समानता नास्ति। एतत् शब्दद्वयं सर्वेभ्यः शब्देभ्यः पृथगेव भिन्नः एव अस्ति। अतः विशिष्य
एतयोः कण्ठस्थीकरणं करणीयम् इति तात्पर्यम्। अत्र कोऽपि सन्देहः अस्ति चेत् प्रष्टुमर्हन्ति। एवञ्च भवतां पाठ्यक्रमे विद्यमानाः स्वरान्तशब्दाः व्यञ्जनान्तशब्दाः प्राधान्येन समाप्ताः। विशिष्टशब्दाः ये सन्ति ते रूपचन्द्रिकादिग्रन्थेषु अवलोकनीयाः, पठनीयाः। सन्दर्भानुसारं यत्र कुत्रापि गद्यपद्यादिषु आयान्ति तदा विशिष्य एतादृशपुस्तकानाम् अवलोकनं कृत्वा ते शब्दाः ज्ञातव्याः। इतोपि बहवः शब्दाः सन्ति। ईकारान्त स्त्रीलिङ्गः उक्तः, ईकारान्त पुल्लिङ्गोऽपि अस्ति, उकारान्त स्त्रीलिङ्गः अस्ति, धेनुः रज्जुः इत्यादि शब्दाः सन्ति। एवं बहवः शब्दाः वर्तन्ते। व्यञ्जनान्तेष्वपि जकारान्ताः सन्ति। इदानीं तावत् तकारान्ताः उक्ताः। पुनः नपुंसके धनुष् इत्यादि शब्दाः, पुनः नपुंसके पयस् इत्यादि शब्दाः वर्तन्ते। पयस् तेजस् यशस् इत्यादि शब्दाः, ते शब्दाः भवद्भिः रूपचन्द्रिकादि पुस्तकादि दृष्ट्वा पठितुं शक्यन्ते। यदि क्वापि सन्देहः अवश्यं पृच्छन्तु। इदानीं वयम् अग्रिमं विषयं प्रति प्रविशामः। तत्र विभक्तिवल्लरी इति किञ्चित् पुस्तकमस्ति। संस्कृतभारत्या प्रकाशितमस्ति। कदाचित् द्रष्टुं शक्नुवन्ति वा? विपरीतं दृश्येत कदाचित्। संस्कृतभारत्या प्रकाशितम् इदं पुस्तकं विभक्तिवल्लरी इति लघुपुस्तकमस्ति। 20 रूप्यकाणि तस्य पुस्तकस्य। किञ्चित् वाक्यज्ञानार्थम् अयं भागः स्वीकृतः अस्ति। तत्र पुस्तके यथा अस्ति तथैव अत्र मया पीपीटी निर्मितमस्ति। अतः भिन्नं नास्ति, एकमपि अक्षरम् अन्यद् नास्ति। यतोहि तदेव पुस्तकं स्थापितमस्ति। अतः तत् पुस्तकं सर्वेषां हस्ते सम्प्रति न स्यात्, परन्तु स्वीकर्तुं शक्नुवन्ति। तत्र द्वितीयातः आरभ्य सप्तमीं यावत् विभक्तीनां प्रयोगाः वाक्यानि तत्र वर्तन्ते। वाक्ये क्रियासूचकं पदं क्रियापदम्। वाक्ये यः शब्दः क्रियां सूचयति, क्रियां बोधयति, तदेव क्रियापदम्। कर्तृसूचकं पदं कर्तृपदम्। वाक्ये यत् पदं कर्तारं सूचयति, कर्ता इति वदति, तत् पदं कर्तृपदं भवति। यत् कर्म सूचयति तत् कर्मपदं। कर्तृपदस्य क्वचित् प्रथमा भवति, क्वचित् तृतीया भवति। कर्मपदस्य द्वितीया भवति, क्वचित् प्रथमा भवति। परन्तु कर्तरि प्रयोगे यदि स्वीकुर्मः तदा कर्तृपदं प्रथमा विभक्तौ भवति, कर्मपदं द्वितीया विभक्तौ एव भवति। कर्तरि प्रयोगे यदा कर्तृपदं भवति तदा प्रथमा विभक्तौ एव भवति। कर्तरि प्रयोगे कर्मपदं यदि भवति द्वितीया विभक्तौ एव भवति। क्रियापदं परस्मैपदी धातुः अस्ति चेत् पठति, लिखति, हसति एवं भवति। आत्मनेपदी अस्ति चेत् स्पर्धते, पाठते, एधते, पचते एवं रूपेण भवति। तत्र पठ्यते, लिख्यते, हस्यते इतिवत् यते यते इति न भवति। दिवादिगणं परित्यज्य, दिवादिगणे तु य इति अस्ति एव। दिवादिभ्यः शन्, विद्यते, शक्यते, शक्यति एवं रूपेण तत्र तावत् यकारः अस्ति एव। अतः तं गणं परित्यज्य अन्यत्र सर्वत्रापि कर्तरि
आत्मनेपदी वा भवतु परस्मैपदी वा भवतु धातुः तदा य इति न श्रूयते। अतः पठति रचयति इति तु चुरादिगणे अस्ति, अतः चोरयति भावयति रचयति तत्र यकारः दृश्यते। परन्तु यते यते इति प्रयोगः आत्मने नाम कर्मणि एव भवति, परन्तु दिवादिगणे क्वचित् केचन धातवः सन्ति विद्यते कर्तरि एव, एवं शक्यते कर्तरि एव, विद्यते इति भावेपि तथैव कर्तरि अपि तथैव, यतोहि दिवादिगणे अस्ति। दिवादिभ्यश्यन् इति तत्र य इति स्वभावतः एव अस्ति, अतः तं गणं परित्यज्य अन्यत्र सर्वत्रापि कर्तरि यते इति न भवति कर्मणि अथवा भावे। इदानीं पश्यन्तु उदाहरणं, बालकः पाठं पठति, बालिका मालां रचयति, सः फलं खादति। अत्र पाठं पठति एवं मालां रचयति, फलं खादति। त्रिषु वाक्येषु द्वितीया विभक्तौ एव अस्ति, यतोहि क्रियापदं पठति रचयति खादति इति कर्तारमेव बोधयति। अतः एतत् कर्तरिवाक्यं। कर्तरिवाक्ये कर्ता कस्यां विभक्तौ भवति इत्युक्ते प्रथमा विभक्तौ भवति। अतः बालकः बालिका सः एवं रूपेण प्रथमा विभक्तौ एव अस्ति। बालकः पठति, बालिका रचयति, सः खादति इति तयोः कर्तृक्रियापदयोः साक्षात् सम्बन्धः। पाठं पठति, मालां रचयति, फलं खादति, अत्र कर्मवाचकं पदम्, अतः द्वितीया विभक्ति। यदि कर्मणि वक्तव्यं तर्हि बालकेन पाठः पठ्यते, बालिकया माला रच्यते, तेन फलं खाद्यते, एवं रूपेण विभक्ति विपरिणामो भवति। तत् सद्यः इदानीं नास्ति, मास्तु। अतः बालकः पाठं पठति इति कर्तरिवाक्यम् इति कृत्वा कर्तृपदं प्रथमा विभक्तौ अस्ति, कर्मपदं द्वितीया विभक्तौ अस्ति। त्रिषु वाक्येषु अपि समानं। नपुंसके अस्माकं सन्देहो भवति, नाम यः शब्दः नपुंसके वर्तते अथवा न वर्तते इति अस्माकं स्पष्टं ज्ञानं नास्ति। तादृशसन्दर्भे वयं दोषं कुर्मः। कदाचित् विषयं पठति, विषयः पठति इति पठ्यते इति वा वदामः। विषयशब्दः पुल्लिङ्गे वा स्त्रीलिङ्गे नपुंसके वा इति यदि ज्ञानं नास्ति, फलशब्दः नपुंसके वा पुल्लिङ्गे वा इति यदि ज्ञानं नास्ति, तदा कर्तरि कर्मणि प्रयोगसन्दर्भे कश्चन भ्रमः भवितुमर्हति। तदर्थं कोशः द्रष्टव्यः। यदि शब्दलिङ्गविषये सन्देहो वर्तते तर्हि अमरकोशादयः ग्रन्थाः सन्ति, ते द्रष्टव्याः। अतः सन्देहवशात् तत्र पुस्तकम् इति अस्ति, कदाचित् पुस्तकः इति वा अथवा कस्मिन् लिङ्गे अस्ति इति कदाचित् अस्माकं सन्देहः अवश्यं भवति। तदर्थं कोशादयः अवश्यं द्रष्टव्याः। इदानीम् अभ्यासो वर्तते तत्रैव, नाम इदानीम् उदाहरणम् उक्तं, बालकः पाठं पठति, बालिका मालां रचयति, सः फलं खादति, एवं रूपेण तत्र उदाहरणत्रयं भवतां पुरस्तात् उपस्थापितं। तदाधारेण इदानीम् अभ्यासो वर्तते। तत्र आवरणे स्थितानां शब्दानाम् उचितानि रूपाणि रिक्ते स्थले लिखत इति अस्ति। इदानीं कथनीयं, सः प्रतिदिनं ग्रन्थः पठति इत्येव केचन प्रयुञ्जते, यतः हिंदी भाषासु वो प्रतिदिन रोज ग्रंथ पढ़ता है, तर्हि वह रोज ग्रंथ पढ़ता है, ग्रंथ इति अस्ति तर्हि ग्रंथः इति साक्षात् भाषानुवादं कुर्मः चेत् ग्रंथः पठति इत्येव भवेत्।
परंतु सः प्रतिदिनं ग्रंथम पठति इति वक्तव्यम्। वो रोज ग्रंथ को पढ़ता है इति, ग्रंथ को पढ़ता है, ग्रंथम पठति इति सब्जेक्ट, तत्र कर्म। अतः द्वितीया घटितं वाक्यमेव भवेत्, पदमेव भवेत्। अतः ग्रंथं पठति इत्येव प्रयोगः कर्तव्यः, कदापि ग्रंथः पठति इति न भवति। तर्हि ग्रंथः पठति चेत् सः किं करोति? निद्राति इति भवेत्। सः प्रतिदिनं ग्रंथं पठति इति, ग्रंथः पठति इति न। एवमेव उदाहरणानि सन्ति। अत्र भवन्तः एव इदानीं वदन्तु, यतोहि अभ्यासः अस्ति, सुलभः अस्ति। कः वदति, का वदति? दृश्यते कर्मकरः खलु? वृक्षं सिञ्चति। सज्जनाः धर्मं पालयति। सज्जनः, सज्जनः। सज्जनाः धर्मं पालयति। अहं शब्दं शृणोमि। सा इतिहासं स्मरति। ते विद्यालयं गच्छन्ति। सेविका आपणं गच्छति। स्वामिनी सेविकाम् आह्वयति। समीचीनं। सर्वत्रापि द्वितीया विभक्तेः प्रयोगः अस्ति। इदानीम् अन्ये पठन्तु। जनकः पत्रिकां पठति। बालकः जननीं नमस्करोति। माता पुत्रीं बोधयति। इदानीं पुत्री मातरं बोधयति खलु? समीचीनं, समीचीनम्। अग्रे माता पुत्रीं बोधयति। न सत्यं, समीचीनम्। एवमेव मया हास्यं कृतं तावदेव। वाक्यं समीचीनमस्ति। अग्रे एतानि वाक्यानि पठत। रामः पाठं पठित्वा, इदानीं पश्यन्तु, किञ्चित् वाक्यं दीर्घं क्रियते। तत्र कर्ता कर्म क्रियापदम् इति विषयत्रयमेव आसीत्। इदानीं किञ्चित् इतोपि दीर्घं वाक्यं क्रियते। तत् अत्र उदाहरणानि भवन्तः किञ्चित् लक्ष्ये स्थापयन्तु, कुत्र कुत्र द्वितीया वर्तते। एतदनुसारम् अग्रे वाक्यनिर्माणं कर्तव्यम्। रामः पाठं पठित्वा निद्रां करोति। रामः पाठं पठित्वा निद्रां करोति नाम वाक्यद्वयम् आसीत्, तद् एकमेव वाक्यं कृतं। रामः पाठं पठति, रामः निद्रां करोति इति वस्तुतः वाक्यद्वयम्। वाक्यद्वयं मिलित्वा इदानीम् एकमेव वाक्यं कृतं, यतोहि तत्र त्वा इति प्रत्ययान्त शब्दः अस्ति। रामः पाठं पठित्वा, राम पाठ को पढ़कर सोता है। रामः पाठं पठित्वा निद्रां करोति। बालकः हस्तं प्रक्षाल्य भोजनं करोति। छात्राः पाठं पठितुं विद्यालयं गच्छन्ति। पठित्वा प्रक्षाल्य इति तत्र अर्थसमानता अस्ति। पठित्वा पढ़कर, प्रक्षाल्य धोकर इति पढ़कर धोकर एवं रूपेण तथैव पूर्वकालिकी क्रिया अस्ति। परन्तु अत्र तृतीयवाक्ये छात्राः पाठं पठितुं, पठित्वा इति आदौ क्रिया भवति, पठितुम् इति चेत् अनन्तरक्रिया भवति। छात्राः पाठं पठितुं विद्यालयं गच्छन्ति, तर्हि आदौ विद्यालयगमनम् अनन्तरं पठनं। पूर्ववाक्यद्वये आदौ पठनक्रिया प्रक्षालनक्रिया अनन्तरं निद्रा अनन्तरं भोजनम्। अतः पठितुम् इति चेत् भविष्यति काले, अग्रे इत्यर्थः। पठित्वा इति वदामः इदानीम् आदौ, तत् इत्यर्थः। बालिका पाठं पठन्ती एव निद्रां करोति, एतत् प्रेजेंट कंटिन्यूस टेंस।
नाम इदानीं चलति, पठन्ती अपि वर्तते, निद्रामपि कृतवती, नाम निद्रामपि कुर्वती अस्ति इति तात्पर्यम्। अतः पाठं पठन्ती एव निद्रां कृतवती, निद्रां करोति इति वा। अतः पठन्ती इति कंटिन्यूस निरन्तरक्रिया, इदानीमपि सा क्रिया चलति। पाठं पठन्ती एव, पठित्वा निद्रां करोति इति न, निद्रां कृतवती इति न, पठन्ती पुस्तकम् एवमेव अस्ति। परीक्षा समये अधिकं पठामः, प्रातः उत्थाय सायङ्काले रात्रौ निद्रां विहाय, तदा किं भवति, पुस्तकम् उद्घाटयामः, एवं भवति झटिति कदाचित् पुस्तकं तत्र पतति, वयं हस्तम् एवं धृत्वा उपविशामः, कदाचित् एवमपि भवति। अतः ये पठन्ति तेषां भिन्न अनुभवाः अवश्यं भवन्ति बाल्यकाले सर्वेषाम्। अस्माकमपि एवमेव अनुभवः अस्ति, नाम पठन्तः एव निद्रां कुर्मः, पुस्तकं कदाचित् हस्तात् पतति, अतः पठन्ती एव निद्रां करोति इत्यस्य एतद् उदाहरणं सर्वेषामपि अनुभवः स्यात् कदाचित्। अस्तु, इदानीम् अत्र अवलोकयन्तु, पठित्वा प्रक्षाल्य पठितुं पठन्ति एवं रूपेण तत्र विशिष्य वर्णलेपनं कृतमस्ति, तद् अवदधतु। इदानीं तदेव उच्यते, एतेषु पूर्वोक्तेषु वाक्येषु चतुरस्रचिह्नेन बॉक्स क्रमशः त्वान्तं ल्यबन्तं तुमुन्नन्तं शत्रन्तं, त्वान्तं पठित्वा ल्यबन्तं प्रक्षाल्य तुमुन्नन्तं पठितुं शत्रन्तं पठन्ति इति च पदं सूचितं। तेभ्यः पूर्वं स्थितानि कर्मपदानि कानि, पाठं हस्तं पाठं पाठम् इति तत्र पूर्वं यानि कर्मपदानि उक्तानि तेषां अधो कर्मपदानि अधो रेखया सूचितानि, नाम अंडरलाइन तत्र कृतमस्ति। तेषामपि द्वितीया भवति इत्येतम् अंशं परिशीलयता, नाम तत्र कर्मद्वयमस्ति। पाठं पठित्वा इत्यत्र पाठम् इति कर्म, निद्रां करोति इत्यत्र निद्राम् इति कर्म। अतः एकस्मिन्नेव वाक्ये कर्मद्वयमस्ति, यतोहि क्रियाद्वयमस्ति, पठनक्रिया अपि अस्ति, करणक्रिया अपि अस्ति। कर्णा, निद्रा कर्णा इति सा क्रिया अपि अस्ति। अतः कर्मद्वयं भवितुम् अर्हति। एकस्मिन्नेव वाक्ये क्रियाद्वयमस्ति इति कृत्वा कर्मद्वयं भवितुम् अर्हति। यथा पाठं पठितुं विद्यालयं गच्छन्ति, पठनक्रिया अस्ति, गमनक्रिया अस्ति। पाठं पठन्ती निद्रां कृतवती, पठनक्रिया अस्ति, पुनः करणक्रिया वर्तते। एवं अत्र निद्रां करोति, भोजनं करोति, विद्यालयं गच्छन्ति इति तु पूर्वमेव जातम्। पाठं पठित्वा हस्तं प्रक्षाल्य पाठं पठितुं पाठं पठन्ति, अत्रापि कर्मवाचकं पदमस्ति, तस्यापि द्वितीया विभक्तिः भवति इति वक्तुम् एतं विषयम् आरब्धवान् अस्ति। नाम वाक्यम् इदानीं किञ्चित् दीर्घं कृतम्। इदानीं वदन्तु भवन्तः, तदाधारेण भवती विषयः ज्ञात्वा अग्रे पठतु। भवती विषयं ज्ञात्वा अग्रे पठतु। छात्राः प्रश्नं पृष्ट्वा विषयं जानन्ति। बालिका लेखनीं पातयित्वा रोदनं कृतवती। ते पत्रिकां पठित्वा विषयं जानन्ति। माता पाकं समाप्य सखीगृहं गतवती। भवान् सदा सज्जनानां व्यवहारम् अनुसृत्य गच्छतु। समीचीनम्। अग्रे अन्ये पठन्तु। अन्ये ये न पठितवन्तः। सः देवीं नमस्कृत्य विद्यालयं गच्छति। भगिनी शाटिकां प्रक्षाल्य आतापे प्रसारितवती। अभ्यासं कर्तुं मम समयः नास्ति।
भक्तम् अनुग्रहीतुं देवः भूलोकम् आगतवान्। अङ्कनीं क्रेतुं सा आपणं गतवती। सः मित्रस्य टिप्पणीं स्वीकर्तुं तस्य गृहं गतवान्। टिप्पणी इति नोट्स् इत्यर्थः। नोट्स् अत्र पश्यन्तु, अनुग्रहीतुम् इति शब्दविषये बहूनां सन्देहो भवति। अनुगृहीतुं गृ कृष्ण कृ इति लेखनीयं वा अथवा ग्र लेखनीयं वा इति बहूनां सन्देहो भवति। तत्र यत्र कित् कित् प्रत्ययः अस्ति, नाम इदानीं कता प्रत्ययः, क्तवतु प्रत्ययः, तत्रैव गृ इति भवति। गृ अन्यत्र सर्वत्रापि ग्र इत्येव। अनुग्रहीतुम् एकम् उदाहरणं वदामि। इदानीम् अनुग्रहीतवान् इति वक्तव्यं वा अनुगृहीतवान् इति वक्तव्यं वा? अनुगृहीतम् इति वक्तव्यं वा अनुग्रहीतुम् इति वक्तव्यं वा? वक्तुं शक्नुवन्ति? क्तवतु प्रत्यय ऋकारान्त। ऋकारान्त। अतः अनुगृहीतवान् इति खलु, अनुगृहीतवती। क्ता अस्ति चेदपि अनुगृहीतम्, अनुगृहीतः, अनुगृहीता एवं रूपेण रु एव भवति। अत्र तावत् तुमुन् प्रत्ययः, अतः कित् प्रत्ययः नास्ति। तेन कारणेन अनुग्रहीतुम् इत्येव। अनुग्रहीतुं, कदापि अनुगृहीतुम् इति प्रयोगः न शुद्धः। अग्रे अन्ये पठन्तु। अन्ये तूष्णीं सन्ति, नाम वदामि वा अथवा स्वयमेव पठन्ति? निवेदिता। आं महोदय। एतत् वाक्यं पठति वा? शिशुः स्मरन् रोदनं कृतवान्। मात्रान् भक्तः मन्त्रं पठन्, द्वितीया विभक्तौ मन्त्रं पठन् पूजां करोति। कृषिकः कृषिं कुर्वन् जीवति। बालकाः विद्यालयं गच्छन्तः पाठं स्मरन्ति। आपणिकः ग्राहकान् कस्टमर्स ग्राहकान् सन्तोषम् अनुभवति। पितामहः देवान् पूजयित्वा भोजनं करोति। समीचीनम्। अग्रे अन्ये अरविन्द महोदयः वदति। नास्ति। अतुल्या अस्ति वा? नास्ति। पल्लवी महोदय अहं पठामि। शिशुः अम्बां स्मरन् रोदनं कृतवान्। सः जनाम् आहूय नीतिं बोधयति। छात्रां बोधयन् अध्यापकः तृप्तिं प्राप्नोति। पितामही कथाम् उक्त्वा बालान् तोषयति। कथाः उक्त्वा, तथैव बहुवचने
कथाः अद्य उक्त्वा कथाम् उक्त्वा बालान् तोषयति। कथाः इत्येव बहुवचने खलु। कथा अद्य पाठः पठितुं मम उत्साहः नास्ति। पाठान् पाठान् पठितुं मम उत्साहः नास्ति। गृहस्वामी बान्धवान् सम्प्रेष्य गृहं प्रत्यागतवान्। पत्रिकां पठितुं सः ग्रन्थालयं गतवान्। पत्रिकाः इत्येव बहुवचने। पत्रिकाः पठितुं सः ग्रन्थालयं गतवान्। ओके। अग्रे अधः स्थितानि वाक्यानि पठत। सः पाठं पठति, सः पाठं पठितवान्। अत्र कर्ता कर्म समानमस्ति, कर्तापि समानः कर्मापि समानं, परन्तु क्रिया विषये अथवा वाक्य दीर्घता विषये वैविध्यमस्ति, तदेव अवलोकनीयं। सः पाठं पठति, सः पाठं पठितवान्, सः पाठं पठिष्यति, सः पाठं पठतु, सः पाठं पठित्वा गृहं गतवान्, सः पाठं पठितुं पुस्तकं स्वीकृतवान्, सः पाठं विलिख्य अथवा सः पाठं लिखित्वा गृहं गतवान्, सः पाठं पठन् निद्रां कृतवान् इति सामान्यतः एतादृशवाक्यानि निर्मातुं शक्यन्ते सुलभतया। इतोपि वाक्यानि निर्मातुं शक्यन्ते। उदाहरणार्थम् एवं रूपेण 8 वाक्यानि निर्मितानि। तत्र उदाहरणार्थं नाम अभ्यासः दत्तः। उपरि 8 विधानि वाक्यानि लिखितानि। एतेषाम् आधारेण अधः सूचिते प्रसङ्गद्वये, अत्र एकः प्रसङ्गः अस्ति, अनन्तरम् अपरः अस्ति, प्रथमं वाक्यं दृष्ट्वा अवशिष्टानि 7 वाक्यानि लिखत इति अस्ति। उदाहरणार्थं कविः श्लोकं लिखति इति वाक्यं, कविः श्लोकं लिखति। तर्हि एतद् दृष्ट्वा आहत्य 8 वाक्यानि, नाम एकं तु वाक्यम् उक्तं, 7 वाक्यानि निर्मातव्यानि। कविः श्लोकं लिखति, सः पाठं पठति इत्यस्य स्थाने कविः श्लोकं लिखति इति अस्ति। तर्हि 7 वाक्यानि वक्तव्यानि। कः वदति? अहं वदामि महोदय। यस्, ओके। कविः श्लोकं लिखितवान्। कविः श्लोकं लेखिष्यति। कविः श्लोकं लिखतु। कविः श्लोकं लिखित्वा गृहं गतवान्। कविः श्लोकं लेखितुं पुस्तकं स्वीकृतवान्। कविः श्लोकं विलिख्य अथवा लिखित्वा गृहं गतवान्। कविः श्लोकं लिखन् निद्रां कृतवान्। समीचीनमस्ति। द्वितीयं वाक्यमस्ति बालकः लेखनीं क्रीणाति इति अस्ति। बालकः लेखनीं क्रीणाति। अन्यः अथवा अन्या काचित् वदतु। बालकः लेखनीं क्रीणाति इति वाक्यं। तद्दृष्ट्वा एतद् दृष्ट्वा 7 वाक्यानि वक्तव्यानि। अभ्यासः। कः वदति? का वदति? अन्ये ईश्वर, शेखरः, विनुता, प्रदीपः, सुरेखा। के वदन्ति? अहं वदामि। बालकः लेखनीं क्रीणाति। बालकः लेखनीं क्रीणितवान्। क्रीतवान् इति भवति। क्रीतवान्। बालकः लेखनीं
क्रेष्यति प्रेष्यति क्रेष्यति हम्म बालकः लेखनीं क्रीणातु क्रीणातु वा क्रीणातु समीचीनं क्रीणातु हम्म बालकः लेखनीं क्रीणित्वा गृहं गतवान् क्रीत्वा बालकः क्रीत्वा हौದು बालकः लेखनीं क्रीणितुं पुस्तकं स्वीकृतवान् क्रेतुं पुस्तकं स्वीकृतवान् क्रेतुं बालकः लेखनीं क्रीणित्वा गृहं विक्रीय क्रीत्वा विक्रीय अथवा क्रीत्वा बालकः लेखनीं क्रीणन् कृतवान् निद्रां कृतवान् ओके समीचीनम् एवमेव अन्यद् वाक्यम् इदानीं पुल्लिङ्गे जातं स्त्रीलिङ्गे वदामि माला ग्रन्थं पठति पठति तु अस्ति रचयति इति अस्ति माला ग्रन्थं रचय माला इति नाम ग्रन्थं रचयति तस्य कथं भवति इदानीं कः वदति अहं वदामि महोदय अवश्यं माला ग्रन्थं रचयति माला ग्रन्थं रचितवती माला ग्रन्थं रचिष्यति माला ग्रन्थं रचयतु रचयिष्यति माला ग्रन्थं रचयतु माला ग्रन्थं रचयित्वा गृहं गतवती माला गृहं ग्रथयितुं ग्रन्थं ग्रथयितुं पुस्तकं स्वीकृतवती रचयितुं पुस्तकं स्वीकृतवती माला ग्रन्थं विरच्य गृहं गतवती माला ग्रन्थं पठन्ती निद्रां कृतवती ग्रन्थं रचयन्ती निद्रां कृतवती समीचीनम् अतः पुल्लिङ्गतः स्त्रीलिङ्गे कति भेदाः भवन्ति इति सम्यक् ज्ञातं भवता सम्यक् उक्तं समीचीनम् अग्रे इदानीम् अन्यं शब्दम् अकारान्तं परित्यज्य अन्यं वदामि कविः इति तु जातमेव हरिः इकारान्त पुल्लिङ्गः एवमेव कविः इति इकारान्तः पुल्लिङ्गः जातः भानुः इत्येव स्वीकुर्मः चेत् भानुः कवितां लिखति इति अस्ति इदानीं कर्मपदं स्त्रीलिङ्गे अत्र तु विशेषः नास्ति भेदः नास्ति तथापि वाक्यप्रयोगार्थं दीयते भानुः कवितां लिखति इति वाक्यं भानुः कवितां लिखति कर्तृपदं स्त्रीलिङ्गे जातं कर्मपदं स्त्रीलिङ्गे लिखति इति उक्तमेव तथापि भवतु कर्मपदं परिवर्तितं कः वदति भानुः कवितां लिखति अवश्यं भानुः कवितां लिखति भानुः कवितां लिखितवान् भानुः कवितां लेखिष्यति
भानुः कवितां लिखतु। भानुः कवितां लिखित्वा लिखित्वा पुस्तकं पश्यति। भानुः कवितां लेखितुं पुस्तकं दृष्टवान्। भानुः कवितां विलिख्य भानुः कवितां विलिख्य अथवा लिखित्वा विद्यालयं गतवान्। भानुः कवितां लिखन् ग्रन्थः पठितवान्। ग्रन्थं पठितवान्। रचितवान्। समीचीनम्। एवं रूपेण अभ्यासः नाम एतादृश वाक्यानि दृष्ट्वा कर्तृपदं कर्मपदं क्रियापदं च परिवर्त्य बहूनि वाक्यानि वयं निर्मातुं शक्नुमः इति। अत्र उपविश्येव नाम एतानि वाक्यानि अष्टौ द्रष्टव्यानि, तर्हि एवमेव इतोपि अष्टौ, अशीतिः, 800, 8,000, कोटिः एवं रूपेण वाक्यानि रचयितुं शक्नुमः इति। एतत् केवलम् उदाहरणमात्रं वर्तते। अद्य एतावदेव वदामि। अग्रिमकक्षायां पुनः अग्रिमभागं स्वीकुर्मः। विभक्तिवल्लरी इति लघु लघु वाक्यानि अत्र सन्ति। सुलभाः पाठाः एव अत्र विद्यन्ते। अतः एतत् पुस्तकम् अस्ति चेत् स्वीकुर्वन्तु, नो चेत् मम पीपीटी द्वारा तु वाक्यानि दर्श्यन्ते एव। अभ्यासार्थम् एतत् पुस्तकम् आवश्यकम्। अतः अद्य शब्दविषये धातुविषये पाठाः समाप्ताः। पुनः विभक्तिवल्लरी इति पुस्तकम् आरब्धम्। तत्र भवतां कार्यं किमस्ति इत्युक्ते भूधातुः 10 लकारेषु आगच्छेत्, पुनः एध् धातुरपि 10 लकारेषु पाठः कर्तव्यः। पुनः अकारान्तादयः ये शब्दाः सन्ति बहुभिः ज्ञायन्ते एव, ये शब्दाः न ज्ञायन्ते तान् शब्दान् भवन्तः सम्यक्तया कण्ठस्थीकुर्वन्तु, येन सुलभतया अन्येपि शब्दाः समये स्मर्यन्ते, समये झटिति वाक्यानि निर्मातुं शक्नुमः। अन्यथा वाक्यप्रयोगावसरे एव क्रियापदानि चालनीयानि भवेयुः, शब्दाः चालनीयाः भवेयुः। तादृश बाधां निवारयितुम् एते शब्दाः अस्माभिः कण्ठस्थीकरणीयाः, येन वाक्यप्रयोगावसरे शब्दाः स्मर्यन्ते, पुनः सौकर्यमपि भवति। किं नवरात्रकारणेन अल्पाः केवलं 17-16 एव। अस्तु, तर्हि किमपि प्रष्टव्यमस्ति? नास्ति। अस्ति चेत् पृच्छन्तु। बहु कठिनाः पाठास्तु न सन्ति, सुलभाः एव पाठाः, बहुभिः ज्ञातपूर्वाः एव। तथापि विशिष्य कापि जिज्ञासा अस्ति प्रष्टुमर्हन्ति। अन्यथा वयं स्थगयामः। अग्रिम
सप्ताहे पुनः मिलामः। बहु धन्यवादः। भवतः स्लैड्स् बहु समीचीनानि, तत् सर्वं स्पष्टमस्ति। एवं धन्यवादः। धन्यवादः। स्लैड् स्पष्टमस्ति, तत्र विद्यमानमपि स्पष्टमस्ति खलु? आम्। अवश्यं धन्यवादः। धन्यवादः। भवतां पुरस्तात् किमपि भवति चेत् किमपि चिन्तयितुं शक्यते। मयापि पुनः पुस्तकं विना वक्तुं शक्यते इति कृत्वा तत् तावत्। ओके। नवरात्रिपर्वणः शुभाशयाः महोदय। अवश्यं महोदय। भवतेपि अमेरिकादेशे दुर्गामातुः तत्र भवति वा पूजा? भारतीयाः कुर्वन्ति? इदानीं तु अहं गृहेषु मैसूरुनगरे अस्मि। ओहो, एवं वा? आमां। मैसूरुनगरे कदा आगतवान्? आम्। एतत् रेकार्ड् स्थगयतु पर्याप्तं। नो चेत् रेकार्डिङ्ग् मध्येपि मैसूरु आगच्छति। मैसूरुनगरे दसरा इति विशिष्टतया चलति। आम्।